श्री गणेशाय नमः। अथ शान्त्यध्यायः। हरिः ॐ मारितं वाचं द्रौपदये मनोजयोः द्रौपदये कामपराणं द्रौपदये चक्षोः श्रोत्रं द्रौपदये भागोजः सहौजो मयि प्राणापाणौ जन्मे चिरं चक्षुभो हृदयस्यमनसोपादीर्णं बृहस्पतिर्मिणे तद्दधातु सन्नो भवतु भुवनस्य दृष्पतिः भूर्भुवः स्वः गायत्री स्मरणम् कायानश्चितरा भुवदोति तदा वृदः सकाकायासतिष्ठाया वृद कष्ट्वा तृतीयो मदानां मध्वं हृष्टोमत्सदं दशः वृणाचिदारुजे वसु अभिगुणः सखीनामविदा जरिणाम् शरं भवाज्योतिभिः कायात्मन्तोद्यामिप्रामन्दसे गृहन्ना कया सोदृभ्य आभर इन्द्रमिपद्या राजति सन्नो अस्तोदिपदे तदुपादे सन्नो मितराः संवरुणः सन्न भवत्तज्जमा सन्न इन्द्रमृहर्मदेः सन्न विष्णोरुक्रामः सन्नोत्पादः पभदागुं सन्नस्पतोर्जः सन्नः कालिकरतद्येवः परजन्यो अभिवर्षतु आहानिदं भवन्तु नः सर्वं रात्रिः प्रतिधीयताम् सन्न इन्द्राणी भवतां महोभिः सन्न इन्द्रा वरुणा जाताहव्य सन्न इन्द्रा मोघण पाजतादौ समिन्द्र सोमासुविताय सञ्जोः सन्नो देवीरविष्टय आपो भवन्तु पीताय सञ्जोरभितरवन्तु नः शो नामृथिवीनो भव वृक्षरानिवेशनि गच्छानः सन्मसपदाः आपो हिष्टामयो भूवस्थान ऊर्जे दधातन महेरणाय चक्षते यो वः शिवतमो रसस्यभाजयते हनः ओषधीरिव मातरः तस्मा अरङ्गमामवो यद्यक्षयाय जिन्वत आपो जनयथाचनः योः शान्तिरन्तरिक्षद्गुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्मशान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृग्ं हमामिकृत्यम तच्छमा सर्वाणि भूता निशमीचन्ताम् मित्रस्याहञ्चक्षुभ सर्वाणि भूतानि समीक्ष्य नितृत्यचक्षुभासमीक्षामहे सन्ते जगुं हमाज्योक्ते सन्द्रतिजीव्यासञ्ज्योक्ते सन्द्रतिजीव्यासम् नमस्ते हरते
नामस्ते अस्तरदीखे अन्यासे अस्मत्पतन्तो हेतायाः वावतो अस्मद्यज्ञं शिवो भव नमस्ते अस्मभिद्युये नमस्ते स्तवादित्नावे नमस्ते भगवन्नस्तु जगतः स्वाहा समीहते यतो यतः समीहते ततो नो अभयं कुरु अन्यः कौरवराजाभ्यो भयन्नः पाशुभ्यः ओमित्रियाण आप ओघधयः सन्तो दुर्मित्रियास्तस्मै सन्तो ज्योतिमान्धेषि जन्त्य भयन्दस्मः तत्तत्कृदेवहितम् पुरस्तात्सदमुज्जरथ तस्येम शरदः अगम् जीवेम शरदः अगद्गम् श्रेणो याम शरदः सदन्द्रवाम शरदः सदमदीनाः याम शरदः सदम् भूयश्च शरदः सता हरिः